श्री गणेशाय नमः। श्री वेद पुरुषाय नमः। गणनाथ सरस्वती रवि शुक्र बृहस्पति सीतां स्मरे नित्यं वेदवाणी प्रवर्तते। वेदवाणीं प्रवर्तयितः। श्रीदेवताभ्यो नमो नमः। की वल्लभो विजयते श्री हनुमत रामचंद्र देवताभ्यो नमः। अथ पवित्रीकरणाम् ओम पुनन्तु मा देव जनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः। अपवित्रा पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मृत पुण्डरीकाख्यं सभायाभ्यन्तरः शुचिः। वामस्ते जलं गृहीत्वा त्रियाचमनीयं कुर्यात्। ओम केशवाय नमः, ओम माधवाय नमः, ओम नारायणाय नमो नमः। ऋषिकेशायस्तो प्रक्षालनं शिखाबन्धनं मानसो कीर्तनैः मानवायुभिमानो रोगमहनो वशे गुरीरिगः मानो वीरानद्रवामिनावधेर्गन्धः सतमिका हवामहे। स्वरूपिणी महामाया दिव्यतेजा समन्विते तिष्ठदेवी शिखामध्ये तेजोवृद्धि कुरुष्व मे। तेजोवर्धिं कुरुष्व मे। यजमान प्रतिनिधिरूपेण आचार्य वा तिलकं कुर्यात्। स्वस्ति न इन्द्र वृद्धश्रवाः स्वस्ति नः भोगाविश्ववेदाः स्वस्ति नः तारकारिशनेमिः स्वस्ति नः बृहस्पति ददातु। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नातिदेशा मङ्गलम् एषा हृदयसो भगवान् मङ्गलाय तनोहरिः। अथ पृथ्वी पूजनं मा सव्यस्ति नक्षत्र पुष्पमादाय ओम शोना पृथिवी न भवान् क्षरा निवेदने यशानः सर्वसप्रतः। आसन कुर्मासन देवताभ्यो नमो नमः। शिरसा विवन्द्या हाथ जोड़ के आसन से प्रार्थना करेंगे माँ पृथ्वी से। पृथ्वी तो यादृता लोका देवी त्वं विष्णुनादृता त्वं च धारय मां देवी पवित्रां अनेन श्री पृथ्वी आसन देवता पूजने जले प्रियंतां नमः। हाथ में अक्षत पुष्प लेकर शांति पाठ का पठन करेंगे। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं देवाग्रविजयत्राः तिरैरङ्गैः दुष्टवाघोषणं महि देवहितं ततमेन्द्र शरदो हन्ति देवा चित्रान् चक्राजरसन्तनूनं पुत्रासो चित्रपितरा भवन्ति मानमद्यारिगतायुर्गन्ताः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता पिता सपुत्रा च विश्वे देवा अदितिः पञ्चजना अदितिजातमदितिजनित्वं द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिराखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि गणानन्त्वा गणपतिका हवामहे प्रियाणन्त्वा प्रियपतिगुं हवामहे निधीनन्ता निधिपतिका हवामहे वसो मम अहमज। गर्भदानि गर्भदमात्मजाति गर्भदम्बाम्बे अम्बिके अम्बालिके मानयति वसनः सर्वकः शुभत्रिकाङ्गम्बेलवाचनिम्बानि देवता वितर्दुरितानि परासुवादुरान्तान्नया सुवः ओम शांति शांति शांतिर्भवतु सर्वारिष्ट शांतिर्भवतु। अक्षत पुष्प गणेशो परिविक्रयिताः। हाथ जोड़ के भगवान गणेश जी के द्वादश नामों का स्मरण करेंगे। ओम सुमुख सैकदंतस्य कपिलोकज कर्णकाल लम्बोदरस्य विकटो विघन्नासो विनायकः धूम्रकेतु गणादक्षो बालचन्द्रो गजानन द्वादशेतारिणापादेय पटे श्रूयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा सङ्ग्रामे सङ्कटे चैव विघ्नतस्य न जायते। शुक्लाम्बरधरं देवां सतीवर्णं चतुर्भुजां प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तमीप्सितार्थसिद्ध्यर्थं पूजितो या सुरासुरैः सर्वविघ्नहराय तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नातिदेशा मङ्गलाभीष्टां भगवान् मङ्गलाय स्तनो हरि। देवालग्नां सोदेनां तदेवाधाराबलं चान्दबलं तदेवा विद्याबलं देवाबलं तदेवा लक्ष्मीपतिस्ते गयोगा स्मरामि। नवते समयते सम्पदते सम्पराजयामिन्द्रवरस्यामोदयसोजनार्दनाविनायकं कुरुम्बानं ब्रह्म विष्णु महेश्वरा सरस्वती प्रणं जातः सर्वे कार्यार्थ सिद्धये। विश्वेशं माधवं दण्डिं दण्डपाणि च भैरवां वन्दे काशिको गङ्गा भवानी मणिकर्णिका दुर्गादक्षं गणपतिं श्रीगोविन्दं किलेश्वरीं तारकेशं महादेवं हनुमन्तं महाबले भैरवमार्तनाथं च पुनितं कालवादृतां भोगनं सततं वन्दे सर्वकार्यार्थ सिद्धये। अनेनाः भगवान गणेश जी को रिद्धि सिद्धि शुभ लाभ सहित प्रणाम करेंगे। सिर झुकाकर शिव माँ पार्वती को प्रणाम करेंगे, नारायण और माँ लक्ष्मी को, इंद्र इंद्राणी देवताओं को प्रणाम करेंगे, सभी देवी देवताओं को, शक्ति पीठों को, स्थान के ऊपर ही विराजित श्री पंचमुखी बाबा को प्रणाम करेंगे, आए हुए ब्राह्मणों को प्रणाम करेंगे, सभी संत ऋषि मुनियों को प्रणाम करेंगे। एतत् कर्म प्रधान देवता श्री राम पंचमुखी हनुमत देवताभ्यो नमो नमः। तथा संकल्पम आदाय सीधे हाथ में गंध अक्षत पुष्प जल दक्षिणा लेकर भगवान का प्रतिज्ञा संकल्प करेंगे। भगवान श्री हरि का नाम का उच्चारण करते हुए 3 बार ओम विष्णुर विष्णुर विष्णुः श्रीमद् भगवतो महापुरुषस्य विष्णोराज्ञा प्रथमानस किल ब्रह्माण्डान्तर्गति भूमण्डल मध्य शब्ददीप मध्यवर्तिनी भारतवर्षी पृथ्वी आर्याव्रतान्तर्गति ब्रह्मावर्ते कन्याकुमारिकनाम क्षेत्रे राजस्थान प्रान्ते जयपत्य नाम नगरी दोषा जिलान्तर्गतिः गालोपसमीपैः पुष्करणां क्षेत्रैः गलतापीठसमीपैः मासानां मासि आस्मिन् मासिः संवत्सराणां 2082 विक्रम संवत विश्वावसूनाम्ने संवत्सराणां दक्षिणायने शरदृतौः आस्मिन् मासिः शुक्लपक्षैः दशमीयां तिथौ विजयादशमीयां तिथौः गुरुवास्त्रान्वितायां गर्नाम्नि करणे शुकर्णानाम्नि योगे नक्षत्र उत्तराषाढानाम्नि नक्षत्रे मकर राशि चंद्रे कन्या राशि सूर्य एतेषु ग्रहेषु यथायतं राशिस्थानेषु सत्सु एवं ग्रह गुण गण विशेषण विशिष्टायां सुपुण्यवेलायां मम गोत्रोत्पन्नोऽहं मम नामोऽहम्। यजमानों के नाम और गोत्र हम उच्चारण कर रहे हैं। अशोक कुमार बनर्जी सांडिल्य गोत्र, ब्रह्मचर्य सुरेश कुमार चौहान वशिष्ठ गोत्र, मणिवास गण मणिशेखरन जम्बू महर्षि गोत्र, निवेदिता जयराम वैष्णवी वैशाली विनीत विश्वनाथन नायर कश्यप गोत्र, ग्रीष्म कृष्ण नायर विनीत विश्वनाथन नायर कश्यप गोत्र, सिंधु विश्वनाथन विश्वनाथन एके सुशीला कृष्णन नायर कृष्णन कुट्टी नायर सबीर शेख कश्यप गोत्र, राबिया जमीर बाबा उल हत रुनिशा हबीबुनिशा उस्मान बाबा निमला सरिता मंजरी कौंडिन्य गोत्र, राकेश चोपड़ा अभिलाष गोत्र, भावना चोपड़ा अभिरूप चोपड़ा आदित्य चोपड़ा संजय धीर कुशल गोत्र, चंद्रकांत रथ आत्रीय गोत्र, नेहा कुमारी आत्रीय गोत्र, आशा कश्यप गोत्र, मोइनक विश्वास अलिम्बन गोत्र, दिनेश राजा नागराजन शाथिंडी महर्षि गोत्र, कैटार्जिना बिल्क्रा नागराजन शाथिंडी महर्षि गोत्र, प्रियंका नंदी कश्यप गोत्र, चंद्रशेखर नागवेणी विहान केशव ईशान दास कश्यप गोत्र, हर्षदास कश्यप गोत्र, महेश शंकर गोंडा पाटिल कश्यप गोत्र, रत्न शंकर गोंडा पाटिल अक्षत रूपेश कुमार अक्षता रूपेश कुमार रूपेश कुमार प्रतीक पटनायक नागेश्वर गोत्र, लोपा मुद्रा पटनायक नागेश्वर गोत्र, शांति पटनायक नागेश्वर गोत्र, ओयो औयो गुप्ता कश्यप गोत्र, मेघा भट्टनागर कश्यप गोत्र, महान गुप्ता कश्यप गोत्र, इंद्राणी गुप्ता कश्यप गोत्र, हितेंद्र कुमार गुप्ता काश्यप गोत्र, प्रमोद कुमार नारायणन अंगीरस गोत्र, डॉक्टर विभू तिवारी भारद्वाज गोत्र, भवानी पोचकुला गोत्र, हेमंत इंगले कश्यप गोत्र, सत्यनारायण भारद्वाज गोत्र, अश्विनी नक्षत्र मेष राशि, शौविक्षिन्ना वत्सव गोत्र, शर्मशिता कसव गोत्र, कन्निका त्रिपाठी सांडिल्य गोत्र, गोपाल चंद्र त्रिपाठी सांडिल्य गोत्र, उषा रानी त्रिपाठी गौतम गोत्र, शंकिता बेलारा काश्यप गोत्र, सुनीता महापात्रा कृष्ण त्रिय गोत्र, ज्योदीप त्रिपाठी सांडिल्य गोत्र, त्रिपाठी गौतम गोत्र, सुचरिता त्रिपाठी गौतम गोत्र, केदार त्रिपाठी गौतम गोत्र, अदिति त्रिपाठी गौतम गोत्र, फैलिक मैनुएल फर्नाडीज कश्यप गोत्र, क्लियर ईरो बोंग काश्यप गोत्र, प्रणव कुमार सुबोध शुक्ला कुत्सत गोत्र, सुबोध शिव कुमार शुक्ला कुत्सत गोत्र, प्रियल प्रणव कुमार शुक्ला कुत्सस गोत्र, कविशा प्रणव कुमार शुक्ला कुत्सस गोत्र, रीता सुबोध शुक्ला कुत्सस गोत्र, जयदेव हीरेंद्र दवे भृगु गोत्र, विनीता सिंह भारद्वाज गोत्र, जी नीला हरितम गोत्र, प्रतीक राजेश जया प्रतीक राजेश जटाकिया कश्यप गोत्र, धरा प्रतीक जटाकिया, राजेश चंदूलाल जटाकिया, भाविनी राजेश जटाकिया, श्री राजेंद्र कौशिक गोत्र, शिवी सुहानी गर्ग गोत्र, संजय कश्यप गोत्र, दीपाली जयदीप शयाली अलीजा अर्निष्ट गाबी कश्यप गोत्र, अरुणिमा मुखर्जी भारद्वाज गोत्र, अरुण मुखर्जी विहान मुखर्जी रीशान मुखर्जी श्वेताली उज्ज्वला कश्यप गोत्र, धनिष्ठा नक्षत्र, प्रदीप मौर्या कश्यप गोत्र, विशाल शिवा गोत्र, अंकित विजय पटोदिया गोत्र, विशाल शिवा गोत्र, थानी गई वेलु, अरुणा थानी गई वेलु, मोहन वेल सेंथिल, कृतिका थानी गई वेलु, आद्य श्री भवानी पोचकुला गोत्र, शिवी सुहाने गर्ग गोत्र, सुमित कुमार कौंडिन्य गोत्र, किरण कुमारी कौंडिन्य गोत्र, अमित कुमार कौंडिन्य गोत्र, अशोक कुमार कौंडिन्य गोत्र, विनय कुमार त्यागी वत्स गोत्र, सविता त्यागी वत्स गोत्र, तनुज त्यागी वत्स गोत्र, मोहक त्यागी वत्स गोत्र, शालिनी त्यागी वत्स गोत्र, राघवेंद्र रोहिणी नक्षत्र वृषभ राशि उपेंद्र गोत्र। सर्वे यजमानस्य अद्य दिवसे हि श्री पंचमुखी हनुमद्देवताः कृपा प्रसाद प्राप्ति अर्थम अविचल भक्ति प्राप्ति अर्थम श्री पंचमुखी हनुमद्देवता प्रसन्न करणार्थी गणेश अंबिकयोसो नवग्रह ब्रह्मादि पंचलोकपाल असंख्या रुद्र कलश पूजन अर्चन उपरांते श्री पंचमुखी हनुमद्देवता पूजन अर्चन करम उपरांते ही हवन करम अहम करिष्ये। ओम जाग्रत धूरमुदयति दैवं तदुसुतय तथैवैति दूरंगमं ज्योतिखं ज्योतिरेकान्तन्मे मनः शिव संकल्पमस्तु। वामस्ते गौरसस्वाणिं गृहीत्वा सव्यस्तेन आच्छादय दक्षिणी जानुनोपरि निधाय ॐ रक्षोहणं बलगहनं वैष्णवीमिदमहन्तं बलगं किरामि मे बालो यम समालो निजकादे नमः तं बलगं किरामि मे सजातो जातो निजखानोद्वितीयाङ्गिरामि उद्घाट्य अभिमन्त्र्य दशो दिशां विक्रयीता पूर्वे रक्षतु गोविन्द आग्नेयं गरुडध्वजाम्यम्यं रक्षतु वाराहो नारसिंहास्तु नारिति वारुण्यां केशव रक्षेत् वायव्यां मधुसूदन उत्तरे श्रीधरो रक्षेत् ईशाने तु गदाध्रा ऊर्ध्वं गोवर्धन रक्षेदस्ति विक्रमा एवं दशो दिशो रक्षेत् वासुदेवो जनार्दन वामपादेन त्रिवार भूमिं ताड़येत। बाएं पैर से भूमि का ताड़न करेंगे। अब भैरू जी महाराज की पूजा करेंगे। हाथ में गंध अक्षत पुष्प लेकर ओम दिव्यराज सेव्यमान पावनादि पंकजां व्यालयाग्निश्रोत्रमिन्दो शेखरं कृपाकर नारदादियोग वृन्द वन्दितां दिगम्बरां काशिकापुरादिना कालभैरवां भजे अवन्तिकापुरादिना कालभैरवां भजे। ध्यानार्थी गन्धक्षत पुष्पाणि समर्पयामि। पूजने जले प्रियन्तां नमः। हाथ में अक्षत पुष्प लेकर माँ गंगा की पूजा करेंगे, वरुण तीर्थों की। ओम जय तीर्थानि प्रचरान्ति सकास्तानि गंगणः तीर्थागुदाश्रय जनीव धन्वानि तीर्थोदकमापयामि स्थापयामि षोडशोपचारैः सम्पूजिता पाद्योपाद्यमस्तु अर्घ्यं मुखे सर्वाङ्ग स्नानं समर्पयामि। एकदन्त्रेण पञ्चामृत स्नानं समर्पयामि। गन्धं विलेपयामि। श्रीखण्ड चन्दनं दिव्यं गन्धाढं सुमनोहरं विलेपनं सुराद्रिटाचन्दनं प्रतिगीयतामक्षतं समर्पयामि। पुष्पमालां पुष्पलिकां समर्पयामि। प्रार्थनापूर्वकं नमस्कारं करोमि। सूर्यमण्डलानि सर्वाणि तीर्थानि आवाहिता कवचेन मतस्मुद्रामाशादीताष्टवार बम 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 वरुणाय नमो नमः। कुम्भमुद्रां प्रदर्शयिता। प्रार्थनापूर्वकं नमस्कारं करोमि। पाशपाणि नमस्तुभ्यं पद्मनी जीवनायकं यावत् कर्म समाप्ति स्यात् तावत् त्वं सन्निधो भव। अनेन श्रीवरुणदेवता पूजने जले प्रियन्तां नमः। वामस्ते गन्धक्षत पुष्पाणि गृहीत्वा दीपार्चनं वा चन्द्रमा मनसो जात सूर्यो जायत शौचादाय अस्य मुखादग्निर्जायत। दीपनाथाय नमो नमः। गन्धक्षत पुष्पाणि समर्पयामि। हि अनेन श्रीदीपदेवता पूजने जले प्रियन्तां नमः। अब भगवान की पूजा करेंगे, गणपति भगवान की बड़े भाव से। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभो सीताय गौरी सुताय गणनाथ नमो नमस्ते। गणानन्त्वा इति मन्त्रेण गणनाथं प्रपूजयिता। ॐ गणानन्त्वा गणपतिग हवामहे प्रियानन्त्वा प्रियपतिग हवामहे निधीनन्त्वा निधिपतिग हवामहे। सोमम अहमजानि गर्भदमातमजाति गर्भदम्। पूर्वस्व गणपति नमः। स्थापयामि। ॐ अम्बे अम्बिके अम्बालिके नमानयति वसनः सखः सुमतिकाङ्गाम्बे नवासने पूर्वस्वम्बिकाय नमः। ॐ पूर्वासनाय नमः। ॐ अनन्तासनाय नमः। ॐ गौर्यै नमः। अञ्जलिं कृत्वा ध्यानार्थी सर्वक्षत पुष्पाणि समर्पयामि। षोडशोपचारैः सम्पूजिता पाद्योपाद्यमस्तु अर्घ्यं मुखे आचमनीयं सर्वाङ्गे जलस्नानं समर्पयामि। एकदन्त्रेण पञ्चामृत स्नानं समर्पयामि। शुद्धोदक स्नानं समर्पयामि। वस्त्रवेष्टनं सुजातो ज्योतिगा धर्मपरूथमादत्ता गन्धं लेपयामि। अक्षतं समर्पयामि। पुष्पमालां पुष्पकलिकां समर्पयामि। हि नैवेद्यं निवेदयामि। ॐ नाभ्यासीदन्तरिक्षगो नैवेद्यान्ते मध्ये मध्ये जलमाचमनीयं समर्पयामि। हि मध्ये मध्ये जल का आचमन करवाएंगे। भगवान को ऋतु फल चढ़ाया, सार पुण्य के लिए दक्षिणा अर्पण की। ओम जद्दत्ताञ्जत्परादानाञ्जत्पूर्ताञ्जास दक्षिणाः तदग्निर्वैश्वकार्मणः श्रुदेवे पुनः दत्ता। मध्ये जलमाचमनीयं समर्पयामि। प्रार्थना पूर्वकम नमस्कारं करूंगी। हाथ जोड़ के भगवान से प्रार्थना करेंगे, जैसे भी हमसे पत्र पुष्प आपकी जो सेवा बन रही है उसे स्वीकार करे और हमें निरंतर आपकी सेवा में बनाए रखे, हमें फल प्रदान करे। भगतार्ति नाशन पराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय जवामनाय भक्ति प्रसन्न वरदाय नमो नमस्ते। गणानन्त्वा इति मन्त्रेण गणनाथं प्रपूजयिता। ॐ गणानन्त्वा गणपतिग हवामहे प्रियानन्त्वा प्रियपतिग हवामहे निधीनान्त्वा निधिपतिग हवामहे वसो मम आहमजानि गर्भदमात्मजाति गर्भधम् अम्बिके अम्बालिके नमालयति कथनः तत्कः सुमतिकाङ्गं नीलवासनिं ज्ञानार्थे अक्षत पुष्पाणि समर्पयामि। तथा नवग्रह देवता पूजना महाकृष्णेन रजसा वृतमाना निवेदयामृजामृजामृजाहिरण्येन सविना रतेना देवो जाति पूर्वस्त सूर्याय नमः। ॐ चन्द्रमसे नमः। ॐ होमाय नमः। ॐ बुधाय नमः। ॐ बृहस्पति नमः। ॐ शुक्राय नमः। ॐ शनीश्वराय नमः। ॐ पूर्व। स्वराभि नमः। ओम भूर्भुवस्वकेतवे नमः। श्री नवग्रह देवताभ्यो नमः। ब्रह्मादि पंचलोकपाल देवता ओम ब्रह्मज्ञान प्रथमं पुरसादशीमतः सुरचाभेन आवह भूर्भुवस्व ब्रह्मणे नमः। ओम रुद्राय नमः। ओम विष्णवे नमः। ओम लक्ष्मी नमः। ओम सरस्वती नमः। असंख्यात रुद्रकलश देवता पूजना भसंख्याता सहस्राणि जय रुद्रादि भूम्यां असंख्यात रुद्रकलश देवताभ्यो नमः। पूर्वे ऋग्वेदाय नमः। दक्षिणे यजुर्वेदाय नमः। पश्चिमे सामवेदाय नमः। उत्तरे अथर्ववेदाय नमः। मध्ये गंगादिनदीभ्यो नमः। जागर्ति सर्वक्षत पुष्पाणि समर्पयामि। षोडशोपचारैः सम्पूजिता। ओम विभ्राट बृहद्विभतु सौम्यां भद्वायुर्दधीजपतामविर्हुतां भारतज्योतजाविरक्षतिग्मना प्रजाः भुवकपुरुधा विराजते। दधन् देवां वहन्ति केतवः दधे विश्वाय सूर्यं मधेना पावकदक्षता भुरञ्जनातं वरुणपश्यति दैव्याभद्रजा रथेन सूर्यत्वजा मध्वादिजग समञ्जाते ताम्रनदायां वेनचित्रं देवानां सर्वथा विश्वदे मदादे तथा निर्मलैकदकुसर्विदां प्रतीचीनां रजनन्दे धुरिमा स्ववर्धते अयं वेन जातय पृथ्वीकल्पाय रजसा विमाने हिमवपाकुसङ्गमे सूर्यशिशनो विभ्रामतिमेरिहन्ते चित्रं देवानां भुजगादनेकां च सर्वित्रस्य वरुणजागेः आपराजावाव्रतवे अन्तरिक्षको सूर्यात्मा जगत तदुगज अहनैना विविधते सुतते विश्वानरः सविता देव एता यथा जुवान भसदान विश्वं जगद्विदेवनीकादयकसवत्रानुदगा अभिसूर्य सर्वं तदेन्द्रदेवशेतरनिर्विश्वकर्षता जातिकृतति सूर्य विश्वमावासिराजनापादसौर्यस्य देवत्वान्दान्महित्वामद्या कृतापि ततः संजवार सविता धात्री मन्त्रपुष्पाञ्जलिं गृहीत्वा। ॐ मुरारे त्रिपुरान्धकारे भानो सदेव मिषुतो बुधश्च गुरोर्धनिराकेतवा सर्वे ग्रहा सन्ति भवन्तु। ग्रहराज्यं प्रयच्छन्ते ग्रहराज्यमनन्ति च ग्रहतो व्यापितं सर्वं त्रैलोक्यं सचराचरः। नमो नमस्ते स्वस्तिका प्रभाय सुश्रेष्ठाराय सुमङ्गलाय सुभाद्रहस्ताय जगदासनाय जलादिनाथाय नमो नमस्ते। पद्मपाणि नमस्तुभ्यं पद्मनी जीवनायका यावत् कर्म समाप्य तावत् सन्निरो भव। पुष्पांजलिं समर्पयामि। पूजने जले प्रियंतां नमः। अब बाबा पंचमुखी भगवान राम का ध्यान करेंगे। हाथ में अक्षत पुष्प लेकर ओम अतुलित बलधामां स्वर्ण शैलापदेहां धनुजवन कृशानां ज्ञानिनामाग्रगण्यां सकल गुण निधानां वानराणां देशा रघुपति प्रिय भक्तां वात जातं नमामि। ओम श्री हनुमते नमः। ओम पवन पुत्राय नमः। ओम अश्वमुखाय नमः। ओम वरामुखाय नमः। ओम रणमुखाय नमः। ओम रामदूताय नमः। सीता शोक निवारणाय नमः। भगवान राम का ध्यान करे। श्री राम राम रघुनंदन राम राम श्री राम राम। राम भरता गज राम राम श्री राम राम रण कर गज राम राम श्री राम राम शरणं भव राम राम। दानार्थी सर्वाक्षत पुष्पाणि समर्पयामि। षोडशोपचार के द्वारा आप पूजा करें। ओम श्री गुरु चरण सरोज रजा निज मन मुकुर सुधारि बरनउँ रघुवर विमल जसु जो दायक फल चार। बुद्धिहीन तनु जान के सुमिरौ पवन कुमार। बल बुद्धि विद्या देहु मोहि हरहु कलेस विकार। जय हनुमान ज्ञान गुण सागर जय कपीस तिहुँ लोक उजागर। राम दूत अतुलित बल धामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगे कुमति निवार सुमति के संगे। कंजन बरन विराज सुबेसा कानन कुंडल कुंजित केसा। हाथ ब्रज और ध्वजा विराजे जे कांधे मूंज जनेऊ साजे। शंकर सुवन केसरी नंदन तेज प्रताप महाजगवंदन। विद्यावान गुणी अति चातुर राम काज करबे को आतुर। प्रभु चरित्र सुनबे को रसिया। राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियहि दिखावा। विकट रूप धरि लंक जरावा। भीम रूप धरि असुर संहारे राम चंद्र जी के काज सवारे। लाए जीवन लखन जियाए। श्री रघुवीर हर और लाए। रघुपति की बहुत बढ़ाई। तुम मम प्रिय भरत भाई सहस बदन तुमरो यस गावे। अस कहि श्रीपति कंठ लगावे। सनकादिक ब्रह्मादि मुनीसा नारद सारद सहित अहिसा। यम कुबेर दिगपाल जाते। कवि गोविंद कहि सके कहाते। तुम उपकार सुग्रीवहि कीन्हा। राम मिलाए राजपद दीन्हा। तुमरो मंत्र विभीषण माना। लंकेश्वर भय सब जग जाना। जुग सहस्र योजन पर भानु। लील्यो ताहि मधुर फल जानो। प्रभु मुद्रिका मेलि मुख माहि। जलधि लांघि गए अचरज नाहि। दुर्गम काज जगत के सुगम अनुग्रह तुम्हारे तेते। राम दुआरे तुम रखवारे। होत न आज्ञा बिनु पैसारे। सब सुख लहे तुम्हारे तुम रक्षक काहू को डरना। आपन तेज समारो आपे। तीनों लोक हांकते कापे। भूत पिशाच निकट नहीं आवे। महावीर जब नाम सुनावे। नासे रोग हरे सब पीरा। जपत निरंतर हनुमत बीरा। संकट ते हनुमान छुड़ावे। मन क्रम वचन ध्यान जो लावे। सब पर राम तपस्वी राजा तिनके काज सकल तुम साजा। और मनोरथ जो कोई लावे। सोई अमित जीवन फल पावे। चारों जुग प्रताप तुम्हारा है प्रसिद्ध जगत उजियारा। साधु संत के तुम रखवारे। असुर निकंदन राम दुलारे। अष्ट सिद्धि नव निधि के दाता। असबर दीन जानकी माता। राम रसायन तुम्हारे पासा। सदा रघु रघुपति के दासा। तुम्हारे वचन राम सुख पावे। जन्म जन्म के दुख मिटावे। अंत काल रघुवर पुर जाई। जहाँ जन्म हरि भक्त कहाई। और देवता चित्तन धरई। हनुमत से दुख करई। संकट कटे मिटे सब पीरा। जो तुम रही हनुमत बल बीरा। जय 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 हनुमान गोसाई। कृपा करहु गुरुदेव की नाई। जो तुम बार पाठ कर कोई छोटे बंद बांस कोय। जो अपने हनुमान तुलसीदास और तुलसीदास की गौरी तुलसीदास जी राखिए नाथ हृदय में डेरा। भवन तनय संकट हरना मंगल मूर्ति रूप राम लखन सीता सहित हृदय बसंत सुर बोलो हनुमान जी भगवान की। रामचंद्र भगवान की। अनेन श्री रामचंद्र हनुमत देवता पूजने जले प्रियंताम नमः। तथा कुंड देवता पूजनम माह वेदी पूजनम ब्रह्मद्विजानां प्रथमां पुरता द्वितीयमता ब्रह्मणे नमः। ओम विष्णवे नमः। ओम रुद्राय नमः। श्री कुंडस्थ देवताभ्यो नमो नमः। गंधक्षर पुष्पाणि समर्पयामि पूजने जले प्रियन्तां नमः। तथा हवन प्रारंभः। ओम प्रजापते स्वाहा। इदं प्रजापते नमः। सोमाय स्वाहा। इदं सोमाय नमः। अग्नये स्वाहा। इदं अग्नये नमः। ओम वरुणाय स्वाहा। इदं वरुणाय नमः। गणेश जी का ध्यान करते हुए उनका हवन करेंगे। हाथ जोड़ के उनसे प्रार्थना करते हुए वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम गंगणपति स्वाहा। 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 गणपति स्वाहा। अनेन हवनेन गणपति देवता होमे जले प्रियंताम नमः। नवग्रहों का ध्यान करते उनका हवन करेंगे। ओम आकृष्णेन रजसावृतमानो निवेशयान्नामृतामृत्यञ्च हिरण्येन सवितारथेन देवो जातिगुणानि वचनं भूर्वासु स्वाहा स्वाहा प्रियंताम नमः। जिन मर्दों को धोखा नहीं लगा है वो तो धोखा लगवा ले। ओम अस्य श्री पंचमुखी हनुमत कवच स्तोत्र मंत्रस्य ब्रह्मा ऋषि गायत्री छंदा हनुमान देवता राम बीजम मम शक्ति चंद्रेति कीलकम रोम कवचामस्त्राय फट विनियोगः। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियूथ समन्वितं बाहुर्वृद्धिशिरुक्तं सर्वकामार्थितं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टाकरालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमे गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनागप्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावि स्वाहा। दुर्गते शरणं तस्य सर्वशत्रुहरं परं जात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलुं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि युद्धजालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि युद्धजालानि धारयन्तं भयापहं स्वाहा। दिव्यमालांबरधरं दिव्यगन्धानुलेपनं सर्वस्वमयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चासमुचितमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। मरकटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकल शत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिणमुखाय करालवदनाय नृसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिमुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तरमुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिणमुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमते मम मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण नरसिंहाय नीलकंठाय पंचमुख हनुमते स्वाहा। अंजनी सुताय वाय पुत्राय महाबलाय रामेश बालवंशकाय सीता सोर्णकुमारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय स्वाहा। पंचमुख हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठे नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्या सर्वसिद्धिलवी नरा कवचस्मृति मात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देवी देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियुत समन्वितं बाहुर्विरुद्धशिरुक्तं सर्वकामार्थिदं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टा करालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो वपुषं भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनागप्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावी स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलुं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि युद्धजालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि युद्धजालानि धारयन्तं भयापहं स्वाहा। दिव्यमालांबरधरं दिव्यगन्धानुलेपनं सर्वस्वमयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चासमुचितमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। मरकटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकल शत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिमुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तरमुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिणमुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमते मम सकल विसराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमते स्वाहा। अंजनी सुधाय वाय पुत्राय महाबलाय रामेश बालुन सखाय सीता सोर निवारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय स्वाहा। पंचमुख हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महा कवचं पठे नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलवी नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियूथ समन्वितं बाहुर्विरतिशिरुक्तं सर्वकामार्थिदं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टाकरालवदनं रघुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृते वपुषं भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनागप्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावि स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलुं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि युद्धजालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि युद्धजालानि धारयन्तं भयापहं स्वाहा। दिव्यमालां वरदरं दिव्यगन्धानुलेपनं सर्वस्मयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुच्यतमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिमुकुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। वरकटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकल शत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नरसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमते मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमते स्वाहा। अंजनी सुधाय वाय पुत्राय महाबलाय रामेश बालुन सखाय सीता सोर निवारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय स्वाहा। पंचमुख हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महा कवचं पठे नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलवी नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरणव रघुवर मल जसु जोदायक फल चारि बुद्धिहीन तनु जान के सुमिरो पवन कुमार बल बुद्धि विद्या देव मय हर मुकलेश विकार जय हनुमान ज्ञान गुण सागर जय कबीर तिहु लोक उजागर रामदूत तुलित बल धामा अंजनी पुत्र पवन सुत नामा महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी कंचन वरण विराज सुवेता कानन कुंडल कुंचित केता हाथ ब्रज और दिया विराजे कांधे कुंजन योता शंकर सुन के श्री नंदन प्रताप महाजगवंदन विद्यावान गुणीति चातुर राम काज करवे को आतुर प्रभु चरित्र सुनवे को रसिया राम लखन सीता मन बसिया सूक्ष्म रूप धरि सिया दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर तारे रामचंद्र जी का समारे लाए जीवन लखन जी आए श्री रघुवीर हर्ष उर लाए रघुपति जी ने बहुत बड़ाई तुम हम प्रिय वर दही संभाई सहस बदन तुम रायत गावे सकल श्रीपति कंठ लगावे तनकादि ब्रह्मादि मुनीता नारद सारद सहित ईता यम वेद कृपाल जहाँ ते कवि गोविंद कह सके कहाँ ते तुम पुकार सुग्रीव कीना राम मिलाए रस बुद्धि ना तुमरो मंत्र वीक्षण माना लंके द्रवय सब ज्ञाना कैसे हो जन पर बानो लीलोताय मधुर फल जानो प्रभु मुद्रिका मेल मुखवाए जल्दी लांग गए दर्जनाए दुर्गम काज जगत के ये ते सुगम अनुग्रह तुमरे ते राम तुम्हारे तुम रखवारे हो तने आज्ञा बिन वही तारे सब शुक्ल तुम्हारी शरणा तुम रक्षका हो को डरना आपे ते लोकाग्रे कापे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नाथे जो करे सब पीरा जब निरंतर पीरा संकट ते नमान चढ़ावे मन क्रम चंद्रान जो लावे सब पर राम तपस्वी राजा तिनके का सकल तुम साजा और मनोरथ सो पहरावे सोई अमि जीवन फल पावे चारों जुग प्रताप तुम्हारा है प्रसिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर कंदन राम दुलारे अष्ट जित नमनि दिगंत पटे नित्यम त्रिलोक वसीकरम पंचवारम पटे नित्यम सर्वशत्रु निवारणम स्वाहा षड्वारम पटे नित्यम सर्वदेव श्रीकरम सप्तवारम पटे नित्यम सर्वकामार्थिदम स्वाहा अष्टवारम पटे नित्यम सर्वसौभाग्यदायकम नववारम पठते नित्यम सर्वसुप्रदायकम स्वाहा दसवारम पटे नित्यम त्रिलोक ज्ञान दर्शनम एकादशम पटे नित्य सर्वसिद्धि नरा कवच स्मृति मात्रेण महालक्ष्मी फलप्रदम स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियूथ समन्वितं बाहुर्वृद्धिशिरुक्तं सर्वकामार्थितं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टा करालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनाग प्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय स्वाहा। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनं मुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनं मुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। दिव्यमालां वरदरं दिव्यगन्धानुलेपनं सर्वस्वमयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुच्यतमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। वरघटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकलशत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नरसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमती मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमती स्वाहा। अंजनी सुताय वाय पुत्राय महाबलाय रामेष्ठ बालवंशकाय सीता सोर नृकुवारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड स्वाहा। पंचमुख हनुमती भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठि नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलभे नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियुत समन्वितं बाहुर्वृद्धिशिरुक्तं सर्वकामार्थिदं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टा करालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनाग प्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावी स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं जात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। दिव्यमालां वरदरं दिव्यगन्धानुलेपनं सर्वस्मयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुचितमनेकविचित्रवर्णं भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। वरघटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वागभिमुखाय सकलशत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नरसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमते मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमते स्वाहा। अंजनी सुताय वाय पुत्राय महाबलाय रामेष्ठ बालवंशकाय सीता सोर नृकुवारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय स्वाहा। पंचमुख हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठि नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलभे नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरणौ रघुवर मल जसु जोदायक फलचारि बुद्धिहीन तनु जानके सुमिरौ पवन कुमार बल बुद्धि विद्या देहु मय हरम कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कबीर तिहु लोक उजागर। रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी। कंचन वरन विराज सुवेता कानन कुंडल कुंचित केता। हाथ ब्रजोर ध्वजा विराजे कांधे मुंजन योतादे। शंकर सुन केसरी नंदन प्रताप महाजगवंदन। विद्यावान गुणी अति चातुर राम काज करवे को आतुर। प्रभु चरित्र सुनवे को रसिया। राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियाहि दिखावा विकट रूप धरि लंक जरावा। भीम रूप धरि असुर तारे रामचंद्र जी का समारे। लाए जीवन लखन जियाए श्री रघुवीर हर्ष उर लाए। रघुपति जी ने बहुत बड़ाई तुम हम प्रिय भरत संभाई। सहस बदन तुम रायत गावे श्रीपति कंठ लगावे। सनकादि ब्रह्मादि मुनीसा नारद सारद सहित ईसा। वेद कृपाल जहाँ ते कवि गोविंद कह सके कहाँ ते। तुम पुकार सुग्रीव कीना राम मिलाए रस बुद्धिना। तुमरो मंत्र वीक्षण माना लंके सर्वे सर्व ज्ञाना। कैसे हो जन पर भानो लीलोताय मधुर फल जानो प्रभु मुद्रिका मेल मुखवाए। जल्दी लांग गए दर्जनाए दुर्गम काज जगत के ये ते। सुगम अनुग्रह तुमरे ते राम तुम्हारे तुम रखवारे। होत न आज्ञा बिन पैसारे सब सुख लहे तुम्हारी शरणा। तुम रक्षा काहू को डरना। आपे ते तीनों लोक आगे गावे भूत पिशाच निकट नहीं आवे। महावीर जब नाम सुनावे नाथे रोग करे सब पीरा। जब निरंतर वीरा संकट ते न मान छुड़ावे। मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा। तिनके का सकल तुम साजा और मनोरथ सो पहरावे। सोई अमि जीवन फल पावे। चारों जुग प्रताप तुम्हारा है प्रसिद्ध जगत। जंत पटे नित्यम त्रिलोक वसीकरम पंचवारम पटे नित्यम सर्वशत्रु निवारणम स्वाहा। षड्वारम पटे नित्यम सर्वदेव वसीकरम सप्तवारम पटे नित्यम सर्वकामार्थ स्वाहा। अष्टवारम पटे नित्यम सर्व सौभाग्यदायकम नववारम पठते नित्यम सर्वसुप्रदायकम स्वाहा। दसवारम पठे नित्यम त्रिलोक ज्ञान दर्शनम एकादशम पठे नित्य सर्वसिद्धि नरा कवच स्मृति मात्रेण महालक्ष्मी फलप्रदम स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियूथ समन्वितं बाहुर्वृद्धिशिरुक्तं सर्वकामार्थितं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टा करालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डमहाबलं सर्वनाग प्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकायमावि स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनं मुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनं मुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। दिव्यमालांबरधरं दिव्यगन्धानुलेपनं सर्वस्वमयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुच्यतमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। बरकटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकल शत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नरसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमती मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमती स्वाहा। अंजनी सुताय वाय पुत्राय महाबलाय रामेश बालवंशकाय सीता सोर नृकुमारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांडनायकाय स्वाहा। पंचमुख हनुमती भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठि नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलवी नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियुत समन्वितं बाहुर्विरतिशिरुक्तं सर्वकामार्थिदं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टा करालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनाग प्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावि स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं जात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। दिव्यमालां वरदरं दिव्यगन्धानुलेपनं सर्वस्मयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुचितमनेकविचित्रवर्णं भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। वरकटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकलशत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नरसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमते करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमते मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमते स्वाहा। अंजनी सुताय वाय पुत्राय महाबलाय रामेश बालवंशकाय सीता सोर नृकुमारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांडनायकाय स्वाहा। पंचमुख हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठि नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलवी नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरणौ रघुवर मल जसु जोदायक फलचारि बुद्धिहीन तनु जानके सुमिरौ पवन कुमार बल बुद्धि विद्या देहु मय हरम कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर। रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी। कंचन वरन विराज सुवेता कानन कुंडल कुंचित केता। हाथ ब्रजोर ध्वजा विराजे कांधे कुंजन योतादे। शंकर सुन केसरी नंदन प्रताप महाजगवंदन। विद्यावान गुणी चातुर राम काज करवे को आतुर। प्रभु चरित्र सुनवे को रसिया। राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियाहि दिखावा। विकट रूप धरि लंक जरावा। भीम रूप धरि असुर तारे। रामचंद्र जी का समारे। लाए जीवन लखन जी आए। श्री रघुवीर हर्ष उर लाए। रघुपति जी ने बहुत बड़ाई। तुम हम प्रिय भरत संभाई। सहस बदन तुम रायत गावे। श्रीपति कंठ लगावे। सनकादि ब्रह्मादि मुनीसा। नारद सारद सहित ईसा। वेद कृपाल जहाँ ते। कवि गोविंद कह सके कहाँ ते। तुम पुकार सुग्रीव कीना। राम मिलाए रस बुद्धि तुमरो मंत्र वीक्षण माना। लंके सर्वे सर्व ज्ञाना। कैसे हो जन पर भानो। लीलोताय मधुर फल जानो। प्रभु मुद्रिका मेल मुखवाए। जल्दी लांग गए दर्जनाए। दुर्गम काज जगत के ये ते। सुगम अनुग्रह तुमरे ते राम तुम्हारे तुम रखवारे। होत न आज्ञा बिन पैसारे। सब सुख लहे तुम्हारी शरणा। तुम रक्षक काहू को डरना। आपे ते तीनों लोक आगे गावे। भूत पिशाच निकट नहीं आवे। महावीर जब नाम सुनावे। नाथे रोग करे सब पीरा। जब निरंतर वीरा। संकट ते न मान छुड़ावे। मन क्रम वचन ध्यान जो लावे। सब पर राम तपस्वी राजा। तिनके का सकल तुम साजा। और मनोरथ सो कोई रावे। सोई अमित जीवन फल पावे। चारों जुग प्रताप तुम्हारा है। प्रसिद्ध जगत उजियारा। साधु संत के तुम रखवारे। असुर निकंदन राम दुलारे। अष्ट जन नवनिधि के दाता। असबर दीन जानकी माता। राम रसायन तुम्हारे पाजा। धार के प्रति नित्यं त्रिलोक्यवशीकरं पंचवारं प्रति नित्यं सर्वशत्रुनिवारणं स्वाहा। षड्वारं प्रति नित्यं सर्वदेवशीकरं। सप्तवारं प्रति नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं प्रति नित्यं सर्वसौभाग्यदायकं। नववारं प्रति नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं प्रति नित्यं त्रिलोक्यज्ञानदर्शनम्। एकादशं प्रति नित्यं सर्वसिद्धिलवीनरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमन्वत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियूथ समन्वितं बाहुर्वृद्धिशिरुक्तं सर्वकामार्थिदं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टाकरालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनाग प्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावि स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलुं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। दिव्यमालां वरदरं दिव्यगन्धानुलेपनं सर्वस्मयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुच्यतमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। वरघटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकल शत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नृसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमते ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमते करालवदनाय नृसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमती मम सकल विश्वराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमती स्वाहा। अंजनी सुताय वायुपुत्राय महाबलाय रामेष्ठ बालवंशकाय सीतासोर नृकुवारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय स्वाहा। पंचमुख हनुमती भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठि नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलवी नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम ईश्वर वाच स्वाहा। अध्यानं प्रवक्ष्यामि शरणु सर्वांग सुंदरम यत्कृतं देव देवेशि ध्यानमनुमत्प्रियं स्वाहा। पंचवक्त्रं महाभीम कपियुत समन्वितं बाहुर्वृद्धिशिरुक्तं सर्वकामार्थितं स्वाहा। पूर्वं तु वानरं वक्त्रं सूर्यकोटि समप्रभं दृष्टाकरालवदनं भ्रकुटीकुटलेक्षणं स्वाहा। अस्यैव दक्षिणं वक्त्रं नारसिंहं महत्वतमतुकृतेजो भीषणं भयनाशनं स्वाहा। पश्चिमी गारुडं वक्त्रं वक्ररुण्डं महाबलं सर्वनाग प्रसन्नं सर्वभूताधिकृतन्तनं स्वाहा। उत्तरं शोकरं वक्त्रं कृष्णदीप्तं भोभयं पाताले सद्वैतालं जर्रोगाधिकृतन्तनं स्वाहा। ऊर्ध्वमयाननं घोरं दान्तवान्तकरं परं हीनवक्रेण विप्रेन्द्र तारकाय महावि स्वाहा। दुर्गति शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पंचमुखं रुद्रं हनुमन्तं दयानिधिं स्वाहा। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु मोदकं रक्षं धारयन्तं कमण्डलुं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। बिन्दिपालं ज्ञानमुद्रां दौनमुनिपुङ्गवम् एतानि उद्जालानि धारयन्तं भयापहं स्वाहा। दिव्यमालां वरदरं दिव्यगन्धानुलेपनं सर्वस्मयं देव हनुमद्दिशतामुखं स्वाहा। पञ्चाशमुच्यतमनेकविचित्रवर्ण भक्तसङ्गप्रसादवीर्यं पीताम्बरादिं कुटैरविशोभिताङ्गं पिङ्गाक्षमयनुस्तं स्मरामि स्वाहा। वरघटस्य महोत्सायं सर्वशोकविनाशनं शत्रुसंहारकं चैतकवचमयापदमरि स्वाहा। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पंचवदनाय पूर्वागभिमुखाय सकलशत्रुसंहारणाय स्वाहा। ओम नमो भगवते पंचवदनाय दक्षिण मुखाय करालवदनाय नृसिंहाय सकल भूत प्रथमनाय स्वाहा। ओम नमो भगवते पंचवदनाय पश्चिम मुखाय गरुडाननाय सकल विस्तराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवाराय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हग्रीवाय सकल जनमस्कराय स्वाहा। ओम पूर्वा कपि मुखे पंचमुख हनुमती ठम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिण मुखे पंचमुख हनुमती करालवदनाय नरसिंहाय राम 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 सकल भूत प्रेतमनाय स्वाहा। ओम नमो पश्चिम मुखी गरुडासनाय पंचमुख वीर हनुमती मम सकल विस्तराय स्वाहा। ओम उत्तर मुखी आदिवाराय लमण सिंहाय नीलकंठाय पंचमुख हनुमती स्वाहा। अंजनी सुताय वायुपुत्राय महाबलाय रामेष्ठ बालवंशकाय सीतासोर नृकुवारणाय लक्ष्मण प्राण रक्षकाय कपि सैन्य प्रकाशाय सुग्रीवाभिमान धैनाय श्री रामचंद्र प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय स्वाहा। पंचमुख हनुमती भूत प्रेत पिशाच ब्रह्म राक्षस अग्नि डाग्नि अंतरिक्ष परमंत्रा पर्यंत्रा प्रतंत्रा सर्वकृत्याटनाय स्वाहा। सकल शत्रु संहारणाय पंचमुख अनुत्तर प्रसादकाय सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु मा कवचं पठि नरा एकवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। द्विवारं तु पठे नित्यं सर्वशत्रु निवारणं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं स्वाहा। चतुर्वारं तु पठे नित्यं त्रिलोक्यवशीकरं, पंचवारं पठे नित्यं सर्वशत्रु निवारणं स्वाहा। षड्वारं तु पठे नित्यं सर्वदेवशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थिदं स्वाहा। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठते नित्यं सर्वसुप्रदायकं स्वाहा। दशवारं पठे नित्यं त्रिलोकज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिलवी नरा कवचस्मृतिमात्रेण महालक्ष्मी फलप्रदं स्वाहा। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरणौ रघुवर मल जसु जोदायक फलचारि बुद्धिहीन तनु जानके सुमिरौ पवन कुमार बल बुद्धि विद्या देहु मय हरम कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कबीर तिहु लोक उजागर। रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी। कंचन वरन विराज सुवेता कानन कुंडल कुंचित केता। हाथ ब्रजोर ध्वजा विराजे कांधे कुंचन योतादे। शंकर सुन केसरी नंदन प्रताप महाजगवंदन। विद्यावान गुणी चातुर राम काज करवे को आतुर। प्रभु चरित्र सुनवे को रसिया। राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियाहि दिखावा। विकट रूप धरि लंक जरावा। भीम रूप धरि असुर तारे। रामचंद्र जी का समारे। लाए जीवन लखन जी आए। श्री रघुवीर हर्ष लाए। रघुपति जी ने बहुत बड़ाई। तुम हम प्रिय भरत संभाई। सहस बदन तुम रायत गावे। श्रीपति कंठ लगावे। सनकादि ब्रह्मादि मुनीसा। नारद सारद सहित ईसा। वेद कृपाल जहाँ ते। कवि गोविंद कह सके कहाँ ते। तुम पुकार सुग्रीव कीना। राम मिलाए रस बुद्धिना। तुमरो मंत्र वीक्षण माना। लंके द्रवय सब सख जाना। कैसे हो जन पर भानो। लीलोताय मधुर फल जानो। प्रभु मुद्रिका मेल मुखवाए। जल्दी लांग गए दर्जनाए। दुर्गम काज जगत के ये ते। सुगम अनुग्रह तुमरे ते। राम तुम्हारे तुम रखवारे। होत न आज्ञा बिन पैसारे। सब सुख लहे तुम्हारी शरणा। तुम रक्षा काहू को डरना। आपे ते तीनों लोक आगे गावे। भूत पिशाच निकट नहीं आवे। महावीर जब नाम सुनावे। नाथ रो करे सब पीरा। जब निरंतर वीरा। संकट ते न मान छुड़ावे। मन क्रम वचन ध्यान जो लावे। सब पर राम तपस्वी राजा। तिनके का सकल तुम साजा। और मनोरथ सो को रावे। सोई अमित जीवन फल पावे। चारों जुग प्रताप तुम्हारा है। प्रसिद्ध जगत उजियारा। साधु संत के तुम रखवारे। असुर निकंदन राम दुलारे। अष्ट जित नवनिधि के दाता। असबर दीन जानकी माता। राम रसायन तुमरे पाजा। धार मुरत के दाता। तुमरे भजन राम सुख पावे। जन्म जन्म के दुख रावे। जहाँ जन परिभक्त गाई और देवता तंदर नमः कर सुख करई। संकट कटे मिटे जब पीरा। जो तुम रे न तल पीरा। जय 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 हनुमान उताई। कृपा करो गुरुदेव किनाई। जो तुम्हार पाठ कर कोई। झूठे बंद मास कोई। हरे हनुमान चालीसा हो। कोई सिद्ध की गौरी सा। तुलसीदास जीरा की नाथ डेरा। पवन तनय संकट हरना। मंगल मूर्ति रूप राम लखन सीता सहित हृदय बताऊं सुर भो पवनमति स्वाहा। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरणौ रघुवर मल जसु जोदायक फलचारि। बुद्धिहीन तनु जानके सुमिरौ पवन कुमार बल बुद्धि विद्या देहु मय हरम कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर। रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी। कंचन वरन विराज सुवेता कानन कुंडल कुंचित केता। हाथ ब्रजोर ध्वजा विराजे कांधे कुंचन योतादे। शंकर सुन केसरी नंदन प्रताप महाजगवंदन। विद्यावान गुणी चातुर राम काज करवे को आतुर। प्रभु चरित्र सुनवे को रसिया। राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियाहि दिखावा। विकट रूप धरि लंक जरावा। भीम रूप धरि असुर तारे। रामचंद्र जी का समारे। लाए जीवन लखन जी आए। श्री रघुवीर हर्ष उर लाए। रघुपति जी ने बहुत बड़ाई। तुम हम प्रिय भरत संभाई। सहस बदन तुम रायत गावे। श्रीपति कंठ लगावे। सनकादि ब्रह्मादि मुनीसा। नारद सारद सहित ईसा। वेद कृपाल जहाँ ते। कवि गोविंद कह सके कहाँ ते। तुम पुकार सुग्रीव कीना। राम मिलाए रस बुद्धिना। तुमरो मंत्र वीक्षण माना। लंके द्रवय सब सख जाना। कैसे हो जन पर भानो। लीलोताय मधुर फल जानो। प्रभु मुद्रिका मेल मुखवाए। जल्दी लांग गए दर्जनाए। दुर्गम काज जगत के ये ते। सुगम अनुग्रह तुमरे ते। राम तुम्हारे तुम रखवारे। होत न आज्ञा बिन पैसारे। सब सुख लहे तुम्हारी शरणा। तुम रक्षा काहू को डरना। आपे ते तीनों लोक आगे गावे। भूत पिशाच निकट नहीं आवे। महावीर जब नाम सुनावे। नाथ रो करे सब पीरा। जब निरंतर वीरा। संकट ते न मान छुड़ावे। मन क्रम वचन ध्यान जो लावे। सब पर राम तपस्वी राजा। तिनके का सकल तुम साजा। और मनोरथ सो को रावे। सोई अमित जीवन फल पावे। चारों जुग प्रताप तुम्हारा है। प्रसिद्ध जगत उजियारा। साधु संत के तुम रखवारे। असुर निकंदन राम दुलारे। अष्ट जित नवनिधि के दाता। असबर दीन जानकी माता। राम रसायन तुमरे पाजा। धार मुरत के दाता। तुमरे भजन राम सुख पावे। जन्म जन्म के दुख रावे। जहाँ जन परिभक्त गाई और देवता तंदर नमः कर सुख करई। संकट कटे मिटे जब पीरा। जो तुम रे न तल पीरा। जय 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 हनुमान उताई। कृपा करो गुरुदेव किनाई। जो तुम्हार पाठ कर कोई। झूठे बंद मास कोई। हरे हनुमान चालीसा हो। कोई सिद्ध की गौरी सा। तुलसीदास जीरा की नाथ डेरा। पवन तनय संकट हरना। मंगल मूर्ति रूप राम लखन सीता सहित हृदय बताऊं सुर भो पवनमति स्वाहा। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरणौ रघुवर मल जसु जोदायक फलचारि। बुद्धिहीन तनु जानके सुमिरौ पवन कुमार बल बुद्धि विद्या देहु मय हरम कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर। रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी कंचन वरण विराज सुवेता कानन कुंडल कुंचित केता हाथ ब्रजोर ध्या विराजे कांधे मुंजन योतादे शंकर सुन के श्री नंदन प्रताप महाजगवंदन विद्यावान गुणी चातुर राम काज करवे को आतुर प्रभु चरित्र सुनवे को रसिया राम लखन सीता मन बसिया सूक्ष्म रूप धरि सियाहि दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर तारे रामचंद्र जी का समारे लाए जीवन लखन जी आए श्री रघुवीर हर्ष लाए रघुपति जी ने बहुत बड़ाई तुम हम प्रिय वर दहि संवाई सहस बदन तुम रायत गावे सकल श्रीपति कंठ लगावे सनकादि ब्रह्मादि मुनीता नारद सारद सहित ईसा यम वेद कृपाल जहाँ ते कवि गोविंद कह सके कहाँ ते तुम पुकार सुग्रीव कीना राम मिलाए रस बुद्धि तुमरो मंत्र वीक्षण माना लंके द्रवय सब ज्ञाना कैसे हो जन पर भानो लीलोताय मधुर फल जानो प्रभु मुद्रिका मेल मुखवाए जल्दी लांग गए जनाए दुर्गम काज जगत के ये ते सुगम अनुग्रह तुमरे ते राम तुम्हारे तुम रखवारे होत न आज्ञा बिन पैसारे सब सुख लहे तुम्हारी शरणा तुम रक्षक काहू को डरना आपे ते तीनों लोक आगे गावे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नाथ रो करे सब पीरा जब निरंतर वीरा संकट ते न मान छुड़ावे मन क्रम चंद्रान जो लावे सब पर राम तपस्वी राजा तिनके का सकल तुम साजा और मनोरथ सो को रावे सोई अमि जीवन फल पावे चारों जुग प्रताप तुम्हारा है प्रसिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर कंदन राम दुलारे अष्ट जित नमनिधि के दाता असबर दिन जानकी माता राम रसायन तुमरे पाजा धार मुरत के दाता तुमरे भजन राम सुख पावे जन्म जन्म के दुख रावे जहाँ जन परिभक्त गाई और देवता चंदर नमस्ते कर सुख करे संकट कटे मिटे जब पीरा जो तुम रे न तल पीरा जय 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 हनुमान उताई कृपा करो देव किनाई जो तुम्हार बाट कर कोई झूठे बंद मास कोई अरे हनुमान चालीसा हो कोई सिद्ध की गौरी सा तुलसीदास जेरा की नाथ डेरा पवन संकट मंगल मूर्ति रूप राम लखन सीता सहित बताऊं सुर भो पवनमति स्वाहा। ओम श्री गुरु चरण सरोज रजा निज मन मुकुर सुधारि वरणव रघुवर मल जसु जोदायक फल चारि बुद्धिहीन तनु जान के सुमिरो पवन कुमार बल बुद्धि विद्या देहु मय हर मुकलेश विकार जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर रामदूत अतुलित बल धामा अंजनी पुत्र पवन सुत नामा महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी कंचन वरण विराज सुवेता कानन कुंडल कुंचित केता हाथ ब्रजोर ध्या विराजे कांधे मुंजन योतादे शंकर सुन के श्री नंदन प्रताप महाजगवंदन विद्यावान गुणी चातुर राम काज करवे को आतुर प्रभु चरित्र सुनवे को रसिया राम लखन सीता मन बसिया सूक्ष्म रूप धरि सियाहि दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर तारे रामचंद्र जी का समारे लाए जीवन लखन जी आए श्री रघुवीर हर्ष लाए रघुपति जी ने बहुत बड़ाई तुम हम प्रिय वर दहि संवाई सहस बदन तुम रायत गावे सकल श्रीपति कंठ लगावे सनकादि ब्रह्मादि मुनीता नारद सारद सहित ईसा यम वेद कृपाल जहाँ ते कवि गोविंद कह सके कहाँ ते तुम पुकार सुग्रीव कीना राम मिलाए रस बुद्धि ना तुमरो मंत्र वीक्षण माना लंके द्रवय सब ज्ञाना कैसे हो जन पर भानो लीलोताय मधुर फल जानो प्रभु मुद्रिका मेल मुखवाए जल्दी लांग गए जनाए दुर्गम काज जगत के ये ते सुगम अनुग्रह तुमरे ते राम तुम्हारे तुम रखवारे होत न आज्ञा बिन पैसारे सब सुख लहे तुम्हारी शरणा तुम रक्षक काहू को डरना आपे ते तीनों लोक आगे गावे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नाथ रो करे सब पीरा जब निरंतर वीरा संकट ते न मान छुड़ावे मन क्रम चंद्रान जो लावे सब पर राम तपस्वी राजा तिनके का सकल तुम साजा और मनोरथ सो को रावे सोई अमि जीवन फल पावे चारों जुग प्रताप तुम्हारा है प्रसिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर कंदन राम दुलारे अष्ट जित नमनिधि के दाता असबर दिन जानकी माता राम रसायन तुमरे पाजा धार मुरत के दाता तुमरे भजन राम सुख पावे जन्म जन्म के दुख रावे जहाँ जन परिभक्त गाई और देवता चंदर नमस्ते कर सुख करे संकट कटे मिटे जब पीरा जो तुम रे न तल पीरा जय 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 हनुमान उताई कृपा करो देव किनाई जो तुम्हार बाट कर कोई झूठे बंद मास कोई अरे हनुमान चालीसा हो कोई सिद्ध की गौरी सा तुलसीदास जेरा की नाथ डेरा पवन संकट मंगल मूर्ति रूप राम लखन सीता सहित बताऊं सुर भो पवनमति स्वाहा। ओम श्री गुरु चरण सरोज रजा निज मन मुकुर सुधारि वरणव रघुवर मल जसु जोदायक फल चारि बुद्धिहीन तनु जान के सुमिरो पवन कुमार बल बुद्धि विद्या देहु मय हर मुकलेश विकार जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर रामदूत अतुलित बल धामा अंजनी पुत्र पवन सुत नामा महावीर विक्रम बजरंगी कुमत निवार सुमत के संगी कंचन वरण विराज सुवेता कानन कुंडल कुंचित केता हाथ ब्रजोर ध्या विराजे कांधे मुंजन योतादे शंकर सुन के श्री नंदन प्रताप महाजगवंदन विद्यावान गुणी चातुर राम काज करवे को आतुर प्रभु चरित्र सुनवे को रसिया राम लखन सीता मन बसिया सूक्ष्म रूप धरि सियाहि दिखावा विकट। विकट रूप धरि लंक जरावा, भीम रूप धरि असुर संहारे, रामचंद्र जी का समारे, लाए जीवन लखन जियाए, श्री रघुवीर हर्ष उर लाए। रघुपति जी बहुत बड़ाई, तुम हम प्रिय भरत संभाई, सहस बदन तुम रायत गावे, सकल श्रीपति कंठ लगावे, सनकादिक ब्रह्मादि मुनीसा, नारद सारद सहित ईसा, यम कुबेर दिगपाल जहाँ ते, कवि गोविंद कहि सके कहाँ ते, तुम पुकार सुग्रीव कीना, राम मिलाए रस बुद्धि, तुमरो मंत्र वीक्षण माना, लंकेश्वर भय सब जग जाना। कैसे योजन पर बानो, लील्योताय मधुर फल जानो, प्रभु मुद्रिका मेल मुखवाए, जल्दी लांग गए दर्जनाए, दुर्गम काज जगत के ये ते, सुगम अनुग्रह तुमरे ते, राम तुम्हारे तुम रखवारे, होत न आज्ञा बिनु पैसारे, सब सुख लहे तुम्हारी शरणा, तुम रक्षक काहू को डरना। आपे ते तीनों लोक के कापे, भूत पिशाच निकट नहीं आवे, महावीर जब नाम सुनावे, नासै रोग हरै सब पीरा, जपत निरंतर हनुमत बीरा, संकट ते हनुमान छुड़ावे, मन क्रम वचन ध्यान जो लावे, सब पर राम तपस्वी राजा, तिनके काज सकल तुम साजा। और मनोरथ सो कोई लावे, सोई अमित जीवन फल पावे, चारों जुग प्रताप तुम्हारा है, प्रसिद्ध जगत उजियारा, साधु संत के तुम रखवारे, असुर निकंदन राम दुलारे, अष्ट सिद्धि नव निधि के दाता, असबर दीन्ह जानकी माता, राम रसायन तुम्हारे पाजा, धार रघुपति के दासा, तुम्हारे भजन राम सुख पावे, जन्म जन्म के दुख बिसरावे। जहाँ जन हरि भक्त गाई और देवता चितन धरई, नमः श्री कर सुख करई, संकट कटे मिटे जब पीरा, जो तुम रे न तल पीरा, जय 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 हनुमान उताई, कृपा करो गुरुदेव की नाई, जो तुम्हार पाठ कर कोई, छूटे बंद मास कोई। अरे हनुमान चालीसा हो, कोई सिद्ध की गौरी सा, तुलसीदास जीरा की जय नाथ हृदय पवन तनय संकट हरना, मंगल मूर्ति रूप राम लखन सीता सहित हृदय बताऊं सुर भो पवन मति स्वाहा। अनेन होमेन श्री पंचमुखी हनुमत देवता होमे जले प्रियंताम नमः। तथा स्वष्टीकृतै अवनाम ओम अग्नये स्वष्टीकृतै स्वाहा। वसुधारावनाम ओम वसोह पवित्रमति जतधाराम वसोह पवित्रमति जत्रधाराम देव स्वा सविता पुनः वसोह पवित्रेण सतधारेण सुपुआ कामदुक्षः वसुधाराय नमो नमः। भगवान को भोग लगाएंगे। ओम नाभ्यासीदांतरिक्षगो कृष्णदेव समवर्तता पृथ्व्यां भूमृतिता श्रोत्राता लोकान कल्पनम प्राणाय स्वाहा। ओम अपानाय स्वाहा। ओम व्यानाय स्वाहा। ओम उदानाय समानाय स्वाहा। मध्ये मध्ये घृतात्मनियम समर्पयामि। प्रार्थना पूर्वकम नमस्कारं करोमि। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धो च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि। क्षम्यतां परमेश्वर पापोऽहं पापकर्माहं पापात्म पाप संभवा त्राहि माम्। सर्व पाप हरो भव। आरार्तिक्यं प्रज्वालय गन्धादि संपूज्य कपूर घोरां करुणावतारां संसार सारां भुजगे सदा भजन्तां हृदयारविन्दे भवां भवानी सहितां नमामि। आरती की जय हनुमान लाला की, दोष दलन रघुनाथ कला की, जागे बल से गिरवर कापे, रोग दोष जग निकट न जावे, अंजन पोत महा दाये संतन के प्रभु सदा सहाय, देवी रघुनाथ पठाए, लंका जार से आसु जलाए, लंका से कोट समुद्र सिताए, जात भवन सुत रन लाए, लंका जारी असुर संहारे, सिया राम जी के काज सवारे, लक्ष्मण मूर्छित पड़े सकारे, आनंद जीवन प्राण उबारे, बैठी पताल तोरे अमकारे, हरि रावण के भुजा उकारे, बाएं भुजा सुर दल मारे, दाहिने भुजा सब संत जन तारे, सुर नर मुनि जय आरती उतारे, जय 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 हनुमान उचारे, कंचन थाल कपूर लोचारी, आरती करते हमारी, जो हनुमान जी की आरती गावे, बस वैकुंठ परम पद पावे, लंका विध्वंस की ओर रघुराई तुलसीदास सब कीर्ति गावे, आरती की जय हनुमान लला की, दोष दलन रघुनाथ कला की, श्री राम जय जय राम। राम श्री राम। आरार्तिक्यम शीतलीकरणम देवादिवंदनम देवो शांतिरांतरिक। यज्ञगुण शान्तिः पृथिवी शान्तिरापः शान्तिलोकतया शान्तिवनसतया सर्वं शान्ति सर्वको शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि। आनार्तिक्यं शीतलीकरणं दीपादिवन्दनं वा मन्त्रपुष्पाञ्जलिं वा जग्नेन जग्नमय जन्त देवातानि धर्माणि महिमानः तदन्ते पूर्वे सद्याः सन्ति देवा। हरि ओम् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। मन्त्रपुष्पाञ्जलिं समर्पयामि। आज देवधाम चैनल के माध्यम से विजयदशमी के पूजा आयोजित मंदिर प्रांगण बाबा से प्रार्थना करते हैं। सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्। सभी की मनोकामना पूर्ण हो। सभी को दशहरा की हार्दिक शुभकामनाएं। आज देवधाम चैनल के माध्यम से जो पूजा हुई है वो संपन्नता की ओर सभी यजमान भक्त मंगल कामना हो, सभी खुश रहे, हमारा आशीर्वाद है, बाबा की कृपा बनी रहे सब पर। जय श्री राम।